ब्रह्मणो वेद अमृतेनावृताम्बुरीम् तस्मै ब्रह्मज ब्रह्माच आयः कीर्तिम् प्रजान् दधुः भागधेयेनैवेनम् प्रणयति ब्राह्मण आर्षेय उद्धरेत् ब्राह्मणो वि सर्वा देवताः सर्वाभिरेवेनम् देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणेव सन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवेदिवे नमस्कुर्यान्ना श्रीलङ्गेर्तजेधेता एव देवताः प्रीणाति पर्याप्त्या अनन्तरायाय सर्वस्तो मोतिरात्र उत्तममहिर्भवति सर्वस्याप्त्यै सर्वस्य जिच्चै सर्वमेव तेनाप्नोति सर्वम् जगति अग्ने यशस्विनो यशसेमवर्पजेन्द्रावतीमुपजति मिहावः अयम् मूर्धा परमेष्ठी सुवर्त्याः समानानामुत्तमश्लोको अस्तु शतम् जीवजरधावर्धमान इत्यपजगमो भवति शतम् शतन्दीर्घमाजन्मूर्त एनावर्धयन्ति शतमेनमेव शतात्मानम् भवति शतमनन्तम् भवति शतमैश्वर्यम् भवति शतमिति शतन्दीर्घमायुः आजुर्धा अग्नेहविटोजिषाणो घृतप्रदेको घृतयो निरेधि घृतम् पीत्वा मधुचारगव्यम् पितेव पुत्रमभिरक्षतादिमम् ॐ अग्निराजिष्मानाजिष्मानग्निरग्निराजिष्मानितीत्याजिष्मानग्निरग्निराजिष्मानिति आजिष्मानितीत्याजिष्मानाजिष्मानिजहस्तकम् हस्तमित्याजिष्मानाजिष्मानिजहस्तम् इति हस्तकम् हस्तमिति जहस्तम् गृह्णाति गृह्णाति हस्तमिति जहस्तम् गृह्णाति हस्तम् गृह्णाति गृह्णाति हस्तकम् हस्तम् गृह्णाच्चेत एते गृह्णाति हस्तकम् हस्तम् गृह्णाच्चेते गृह्णात्येत एते गृह्णाति गृह्णात्येते वै वा एते गृह्णाति गृह्णात्येते वै एते वै वा एते वै देवा देवा वा एते वै देवाः वै देवा देवा वै देवा आयुष्मन्दः आयुष्मन्दो देवा वै देवा आयुष्मन्दः देवा आयुष्मन्दः आयुष्मन्दो देवा देवा आयुष्मन्दस्ते आयुष्मन्दो देवा देवा आयुष्मन्दस्ते आयुष्मन्दस्ते आयुष्मन्द आयुष्मन्दस्त एवैव आयुष्मन्द आयुष्मन्दस्त एव त एवैव तेत एवास्मिन्नस्मिन्नेव तेत एवास्मिन्नो एवास्मिन्नस्मिन्नेवैवास्मिन्नायुराजुरस्मिन्नेवैवास्मिन्नायुः अस्मिन्नायुराजुरस्मिन्नस्मिन्नायुर्दधति दधत्याजुरस्मिन्नस्मिन्नायुर्दधति आयुर्दधति दधत्यायुरायुर्दधति सर्वगुम् सर्वम् दधत्यायुरायुर्दधति सर्वम् दधति सर्वगुम् सर्वम् दधति सर्वमायुराजुः सर्वम् दधति सर्वमायुः सर्वमायुराजुः सर्वगुम् सर्वमायुरेत्येत्यायुः सर्वगुम् सर्वमायुरेति आयुरेत्येत्यायुरायुरेति एतीत्येति आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्छिरो अस्तु मे आयुष्मान् विस्मदः प्रत्यम् आयुषासं विवृद्धिमा शतमाम् भवति शतायः प्रणस्तदेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति